व्यदधुः कतिधा व्यकल्पयन्। मुखं किमस्य कौ बाहू का ऊरुपादा उच्येते। ब्राह्मणोऽस्य मुखमासीत् बाहू राजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समवर्तत। पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन्। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते। दादा पुरस्ताद्य।